इदानीं श्रूयते वा? इदानीं स्वल्पम् इदानीं कावेरीनद्याः वर्णनं क्रियमाणमस्ति। तत्र कावेरी नदी कथमस्ति इत्युक्ते यमुनानद्याः सदृशतया, गङ्गानद्याः सदृशतया, सरस्वतीनद्याः सदृशतया वर्तते इति उक्तम्। इदानीं पार्श्वद्वय्यामपि इत्युक्ते उभयस्मिन्नपि पार्श्वे, कावेरी नद्याः उभयस्मिन्नपि पार्श्वे नैयमिक कर्मानुष्ठान श्रद्धाबद्ध आसन शुद्धावणीसुरारब्ध यः वेदभागः अध्ययनं कृतः। हलो हलो श्रूयते वा? हलो इदानीं श्रूयते। यः वेदभागः अध्ययनं क्रियते तस्य प्रतिदिनम् एकस्य मन्त्रस्य वा अथवा एकस्य अनुवाकस्य वा सन्ध्यावन्दन नित्यकर्मानुष्ठानानन्तरं कर्तव्यम् इति त एव ब्रह्मयज्ञः इत्युच्यते। तर्हि सहस्रं मध्यम् अध्यासीना, सहस्रमध्यम् अजस्रम् इत्युक्ते निरन्तरम् इत्यर्थः। सहस्रपत्रं कमलम् इति कमलस्य मध्ये विद्यमानः कः? श्रीरङ्गराजनामाभिधेयः, श्रीरङ्गराजाभिसरोज विराजमानः, श्रीरङ्गराज नाभिसरोजे नाभिकमले विद्यमानः निखिल निगमन पठन मुखर चतुर्मुखम्। निखिल निगमनं नाम निगमानां वेदानाम् अपि चतुर्णां ऋग् यजुः साम अथर्वण रूपेण वेदानां पठनेन शब्दायमाना या चतुर्मुखवाणी वर्तते ब्रह्मवाणी, तां व्याचक्षमाणानां, व्याचक्षमाणा नाम स्पष्टतया प्रतीयमानानां मदकल मरालयूणां, मदकलं नाम मदेन पीडितानां, मरालः इत्युक्ते तरुणहंसाः, ते मदकल मरालयूणां तरुणहंसानां वरडा परिरम्भ चुम्बनं, वरडा नाम वरडा इत्युक्ते स्त्रीहंसा इत्युक्तः, मरालः इत्युक्ते पुरुषहंसः, वरडा इत्युक्ते हंस योषित हंस स्त्रियः। तर्हि तयोः चुम्बन मुख अनंग संगर, चुम्बनं नाम आलिंगनम् इत्यादि रूपेण विद्यमानम्। अवगतं वा मैडम? संगर प्रक्षोभ समुत्सृत्वरैः अभिरामतामर मध्ये मध्ये न श्रूयते। रस समृद्ध असृणेव तादृश शरीरयुक्तम् अस्ति अयं प्रदेशः, अथवा इयं तत्र कावेरी नदी इति कावेरी नद्याः तत्र विद्यमानाः ब्राह्मणाः अध्ययनपरायणाः वर्तन्ते। एवं वेद पारायणेन तत्र पंड अंशानां अंशीनां तावत् परस्पर सम्बन्धः तादृशरूपेण विद्यमानः वर्तते इति तस्याः नद्याः समीपे उभय प्रदेशे तीरे उभयत्र विद्यमान वैभवः वर्णितः अत्र। अनन्तरं सलीलमाकण्ड निमग्नमूर्तीनां, सलीलम् आकण्डं
सलीलं नाम अतीव लीलया आगण्डं नाम कण्ठपर्यन्तं निमग्नमूर्तीनां नन जलेन आच्छादिताः याः मूर्तयः वर्तन्ते देह सुगात्रीणाम् इत्युक्ते सुन्दर शरीरवतीनां स्त्रीणां वदनैः अदसीये पयसि वदनैः अदसि वदनं नाम मुखम् अदसीयाः नाम कावेर्याः पयसि तत्र भवन्तः जानन्ति इति मन्ये कावेरी तीरे विद्यमानाः स्त्रियः तावत् प्रायेण तत्र जलेषु नदीतीरेषु स्नानादिकं यदा कुर्वन्ति तदा तावत् अत्यन्त क्रीडारताः भवन्ति तर्हि विहाय साध्यसेन आकाशः इति भ्रान्त्या किं जातं तत्र कावेरी नद्या तीरे तत्र स्त्रियः तावत् स्नानादिकं कुर्वन्ति तर्हि तत् श्रुत्वा भ्रान्त्या अयम् आकाशः इति भ्रान्त्या समागतः चन्द्रमाः समीतः किं जातं सन्निहित श्रीरङ्गधाम स्वनाम स्वसमाननाम श्रीरङ्गनाम श्रीरङ्गम् इति यत् धाम स्थानं वर्तते तादृश स्वसमाननाम स्वसमानतुल्यं चन्द्रं विदुः इत्युक्ते चन्द्रः इत्यर्थः एकार्थः विदुः इत्युक्ते विष्णुः इति अर्थः विदुर्विष्णुः चन्द्रे स इति अमरकोशः अतः वदनैः अदसी पयसि विगाय साध्यसेन समागत चन्द्रमाः स्वसनमाननाम विदुर्विरचित अनेकावतार ईर्ष्यायया भगवान् विष्णुः मत्स्यकूर्म वराहादि 10 अवतारैः यत् कृतवान् बहूनाम् अवताराणां कृतवान् तेन रूपेण मान्द्य सम्पादिकायाम् इतरेतर दृढाश्लेषम् मान्द्यम् इत्युक्ते मन्दत्वजनकं भ्रान्तिजनकं यत् इतरेतर आश्लेषं नाम परस्पर आलिङ्गनं तादृश विशेष उन्मिषत्तोषिभिः नाम तोषः नाम सन्तोषः तादृश रूपेण विद्यमान किं कोक दंपति परंपराभिः चक्रवाकपक्षी कोकपक्षिः इत्युक्ते चक्रवाकपक्षी चक्रवाकपक्षिणोः मिथुनं परस्पर आश्लेषः कोक दंपति परंपराभिः निराकृताया मकुण्ठोत्कण्ठेन तत्र तैः चक्रवाकमिथुनाभिः निराकृतं वर्तते नाम एते चन्द्रमाः अत्र वर्तन्ते तर्हि तस्माकम् आलिङ्गनं न भवति इति एवं रूपेण स्त्रीणां मुखान्येव तत्र कावेरी नद्यां याः स्त्रियः स्नानादिकं कुर्वन्ति तदानीम् आकाश इति मत्वा चन्द्रमा आगता इत्युक्तं परन्तु कोकणदम्पती तावत् नागता तादृश अवलोकनेनैव युवा उत्कण्ठेन युवलोकेन निर्निमेष अवलोक्यमानैः अलङ्कृता निर्निमेषम् अवलोक्यमानैः इत्युक्ते नेत्रनिमीलनमेव न कृतं तादृशरूपेण विद्यमानम् अलङ्कृता सरस्वत्याभिमुख्येन सरस्वती नाम वेदशास्त्रस्य या वाणी वर्तते सरस्वती सरस्वती समुद्रे आभिमुख्येन कवेरात्मजेति कवेः आत्मजा इति प्रसिद्धिं सार्थयति इयं नदी कावेरी नदी नाम कवेगे आत्मजा सख्याद्रेगे आत्मजा कन्या इति कारणात् कावेरी इति नाम संजाता अवगतं वा स्वामी आं स्वामी मैडम शान्तनवास्पदतया शान्तनवास्पदं शन्तनोः अपत्यं पुमान् शान्तनवः नाम भीष्मः तारिः भीष्मः एवं शान्तानां समदमादियुक्तानां नवस्तुतयः तादृशरूपेण स्थानतया विद्यमान गाङ्गेय तरङ्गिणी
2 நிமிஷம் இருங்க இருங்க. காங்கேய தரங்கிணி சம்யா மன்மர்த்தயந்தி காங்கேய தரணி பீஷ்ம ஜனனி இது तत्र वर्णितमस्ति नाम अपरतया तत्र गङ्गैर् पुनितमाय कावेरी नडुवुपाट्टु इति आழ்வார் अभिवर्णयति अमुं श्रीरङ्गक्षेत्रं तत्र विद्यमानां कावेरी निधिं च अवगतं वा स्वामी? एवं सज्जन दुहितहरापि सज्जन दुहितं सज्जनानां सम्मज्जन दुहितरं यदा अस्माभिः स्नानं क्रियते तदानीमेव दुरितहरा दुरितं नाम पापं सर्वम् अपहरति तादृशरूपेण निराकृत परिकश्रान्तिः निराकृता या पथिकानां श्रान्तिः समः तादृशरूपेण यं कन्दलयति चक्षुरो रमन्दमानन्दं कन्दलयति इत्युक्ते इयम् उत्पादयति इत्यर्थः। स्वामिन् एतादृशरूपेण इयं कावेरी नदी एतावत् अस्यां नद्यां तावत् स्नानं कुर्वन्ति निमज्जनं कुर्वन्ति तेषां पापं तावत् दूरीकृता भवति एवं पथिकानां श्रान्तिरपि निराकृता भवति ते सर्वे अत्यन्त प्रसन्नाः भवन्ति इति कावेरी नद्याः तत्र वर्णनं कृतमस्त्र। इदानीम् अत्र तुलामासमस्ति तुलामासे अस्माभिः कावेरी क्षेत्रे अहम् इदानीं सम्प्रति कावेरी क्षेत्र समीपे एव अस्मि तत्र कावेरी नद्याः वर्णनम् अस्माभिः यदा भगवतः अनुग्रहेण श्रुतमस्ति। अनन्तरं श्लोकः इदानीं गङ्गासाम्यं कावेर्याः प्रतिपादितं परन्तु इदानीं गङ्गानद्याः अपि आधिक्यम् उन्नतिः अस्याः नद्याः वर्तते इति वदति। प्रहसति भवशोषकारी भवेन परितोषिता सुवर्ण नदी दुर्वर्ण रुचिरपेणैः सख्यसुता जाह्नवीम सख्यसुतां पश्यन्तु। भवः नाम संसारः संसारस्य शोषकरी नाशकरी का इयं नदी एवं भवेन परितोषिता भवः इत्युक्ते शिवः शिवेन संसारेण परिशोषिता। अनन्तरं किं सख्याद्रिसुता सख्याद्रि इति यदा सूर्यकन्या इति यमुना नद्याः नाम वर्तते तद्वत् अस्याः तावत् सख्याद्रेः सुधा इत्येतत् तत्र उत्पन्ना। सुवर्ण नदी नाम शोभनवर्णयुक्ता कनकमयी कावेरी वर्तते। एवं रूपेण दुर्वर्णैः रुचिरपेणैः रुचिराः परस्पर सुन्दरतया फेणम् इत्युक्ते बुद्बुद तरङ्गादयः तादृशरूपेण विद्यमानाम् इयं नदी वर्तते। अवगतं वा? अनेन किं लभ्यते? सुतां जाह्नवीम् असख्य सुतां। जाह्नवी नाम गंगा नदी गङ्गानदीमपि प्रहसति उपहासं प्रापयति इत्यर्थः। इयं कावेरी नदी गङ्गानद्याः उपहासं करोति तादृशरूपेण श्रेष्ठता अस्याः नद्याः वर्तते इति तत्र कविः कावेरी नद्याः वैभवं वर्णयति। प्रहसति भवशोषकरी भवेन परितोषिता सुवर्ण नदी दुर्वर्ण रुचिरपेणैः सख्यसुता जाह्नवीम सख्यसुतां जाह्नवी गंगा नद्याः उपहासं करोति यं कावेरी नदी तादृशरूपेण शिवेनापि परितोषिता भवशोषकरी संसारस्य संसार दुःख नाशकरी वर्तते। इदानीं पुनः श्लोकं वदति किं दुर्वर्ण रुचिरपेणैः इत्युक्ते दुर्वर्णम् इत्युक्ते रजतम् इत्यर्थः रूप्यम् इत्यर्थः। तत्र रूप्यैः मिश्रिताः पेणाः वर्तते। नाम कावेरी नद्याः यद् तत्र पेणं बुद्बुदम् इत्यादिकं वर्तते तत् रजतवत् प्रकाशमाना वर्तते। अनन्तरं
स्वर्णवन्तं विदुःकान्तं रामां हेमापगामिमां दाम्पत्यमनयोरेतदनुरूपं विशोभते पश्यन्तु इमं कान्तं पतिं स्वर्णं कनकम् अस्याः इव प्रसिद्धरूपेण विद्यमानं तत्र हेमापगामिमां इमां कावेरीनदीं हेमापगा हेमः नाम सुवर्णं सुवर्णनदी इत्युच्यते नाम राम इत्युक्ते कान्तिः इत्यर्थः तादृशरूपेण इयं कावेरी स्वर्णनदी कान्ता विदुः जानन्ति अतीव शोभमाना वर्तते अतः एव अनयोः जायापत्योः अनुरूपयोग्यं विशोभते दाम्पत्यमनयोरेतदनुरूपं विशोभते अनयोः दाम्पत्यम् अतीव प्रकाशमाना वर्तते इति कावेरी नद्याः प्रशस्तिम् अत्र कविः वर्णयति इदानीं कृशाणु वदति परिशोभिताम्रपा हलो हेमापगा अस्ति वा हिमसम्बन्धः किं किं हेमापगा आपगाः इत्युक्ते हेमापग आपगाः इत्युक्ते नदी इत्यर्थः हेमवत् आपगा सुवर्णनदी इत्यर्थः हिमसम्बन्धात् तत्र नास्ति तत्र एवं नास्ति तत् हेमापग इत्युक्ते स्वर्णनदी इत्येव अर्थः तत्र किमर्थं वर्ण तत्र वर्णयुक्ता इति न वर्ण्यते अत्र स्वर्णवन्तं विदुःकान्तं रामां हेमापगामिमां दाम्पत्यमनयोरेतदनुरूपं विशोभते इति अनन्तरं कृशाणुः परिशोभिताम्रपार्श्वा मध्यमहितरङ्गराजतः स्फुरिता कथमिव ददाति कीर्तिं कावेरी कनकनिम्नगे तेषा स्वामी इदानीं भवतां प्रश्नः कृशाणुर्करोति स्वामी परिशोभिताम्रपार्श्वा परितः नाम सर्वत्र आसमन्तात् शोभमाना वर्तते किं ताम्रपार्श्वो ताम्रमयौ पार्श्वो नाम पत्र पुष्प फलादिभिः विराजमाना वर्तते इयं कावेरी नदी तादृश मध्यमहितरङ्गराजता स्फुरिता मध्ये मध्ये महिता महारङ्गम् इत्युक्ते तादृशरूपेण राजते रजतसमूह भवन्तः जानन्ति श्रीरङ्गक्षेत्रे यदा कावेरी नद्यां वयं स्नानं कुर्मः तदानीं मध्याह्नकाले सूर्यस्य प्रकाशमानकाले तत्र अन्तः विद्यमान तत्र शुक्तिकायां तावत् रजतवत् फालपल्यं दृश्यते जानन्ति खलु आं स्वामि अतः स्फुरि कथमिव ददाति कीर्तिं कावेरी कनकं निम्नगे तेषा स्वामी भवता असत्यम् उच्यते एषा कावेरी नदी कनकनिम्नगा स्वर्णनदी इति कथं भवता वक्तुं शक्यते भवता अत्यधिकतया कीर्तिः कावेरी नद्याः कृता अस्ति इति कृशाणुः कावेरी नदी विषये निन्दां करोति अनेन श्लोकेन एतावत्पर्यन्तमस्तु स्वामी अस्तु स्वामि धन्योऽस्मि दास